श्रवणदाश्रदा बाहुस्तव हेतयः तासामिशनः परात्येन अमुकागृधि श्रवणदाश्रयरुद्रादिभूम्यां येषागुं सहस्रो जन्मा नमसि अस्मिन्महत्यन्नवे दृक्ष्य भाधि नीलगिरिवासिकण्ठाः सर्वादक्षमात्राः नीलगिरिवासिकण्ठादिगं रुद्रापसृताः ये वृक्षसुन्दरानीलगिरिभाविलोहिताः ये भूतानामदेवदेवशासकवर्धिनः ये अन्यशोयुज्यन्ति पात्रेषु दिनान् ये वधाम्बद्रक्षारुदाविदः दीर्घानि अतिरन्त्यसृकामन्तनुषङ्गिणः ये एतावन्तस्तभूयांसो द्राविदस्तरे ये शाकं सहस्रो जन्मा नमसि नमोर्द्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे दिव्येषामन्नम् अतो वृषमशवस्तेभ्यसप्रातिरदर्शनसप्रति चेत् तसोदीत्यरसोद्वास्तेभ्यो नमस्ते नामडयन्तु यान् दशमस्तनोद्वेषतं भवतिं भेदामि त्रयमुखमजामहे सुगन्धिं मुष्टिवर्धनं द्वार्कमे वन्दनान् नित्यंशिमामृता आदु यो रुद्राग्नयोऽप्सर्षदिशो रुद्रा विश्वा भवनाभि तस्मै रुद्राय नमोऽस्तु यतः श्रमयितुं वासामुच्चवर्मज्जाहन्तवे तां निघ्नस्तमाय्या सर्वान् विजामहे उच्चवै स्वाहा प्राणानाग्रन्सूत्रमाविशान्तकः जनानेन आप्याय स्वाहा नमो रुद्रा विष्णुमुच्चर्मे पाहि दाशिवोम शां दिशां धनिमानस्य सर्वापमुच्चनस्य तु आयुर्वर्धताम् यश्चन्त वादिवचन्त मनस्तमे भावस्तमे समय जयमातिमे विमातिमे रमातिमे प्रथमातिमे अर्ष्मातिमे द्रागयातिमे अत्यशातिमे अन्दातमे दिवसमे रसमे अतिस्मे आम देवाय नमः श्राणं समर्पयामि ज्येष्ठान् महाश्राद्धमक्षतां समर्पयामि समर्पयामि रुद्राय महावर्णात् अक्षतां समर्पयामि कालाय नमः गन्धान् धारयामि सूचన అందించు ఏం కావాలి జరిగిన మంత్రాన్ని బట్టి అందిస్తుండాలి గంధం కాలాయ నమः గంధాన్ ధారయామి అక్కడ ఉంది ఆచారు బలవిగ్రహాయ నమः అక్షతాం సమర్పయామి బలవిగ్రహాయ నమः పుష్పం సమర్పయామి పుష్పాలు కాసిన బెటరా 2 పుష్పాలు పెట్టమను బలవిగ్రహాయ పుష్పం సమర్పయామి బలాయ నమः ధూపమా గ్రహాప్యామి ధూపాన్ని నమస్కారం చేయండి బలప్రభాయ నమः దీపం దర్శయామి ధూపదీపానంతరం శుద్ధ ఆజ్ఞ సమర్పయామి సర్వభూతనాయ నమः నైవేద్యం పెట్టేటప్పుడు పాతి దీపం తీసుకెళ్ళి పెట్టాలి అన్నీ చెప్పాము సీనియరే కదా సీనియర్ వీడు పాతి పెట్టి మొదలుపెట్టి అదే నైవేద్యం ఓం భూర్భువస్సువః దశవితృవరేణ్యం శ్రాద్ధం నార్గణ ఓం ప్రణాయ స్వాహ ఓం ప్రణాయ స్వాహ ఓం జనాయ స్వాహ ఓం ధనాయ స్వాహ ఓం ధనాయ స్వాహ బ్రహ్మణాయ స్వాహ మధ్య మధ్య విదకం సమర్పయామి అమృతావిధాన సూత్రామర్పయామస్తి రక్షణం పాదకృష్ణం ధాన్యనాయ నమః తాంబూలం సమర్పయామి తాంబూలాన్ని నీరాజనం నీరాజన మంత్రాన్ని చేయండి మంత్రం చేస్తున్నాను ఇదిగో निराजनान्तरं शुद्ध आचमनीयं समर्पयामि नन्दगृहेस्तु मंगलानि भवन्तु नित्यश्रेयस्सु नित्यमंगलानि भवन्तु नमस्करोमि नित्यश्रेयस्सु नित्यमंगलानि भवन्तु नमस्करोमि जय श्रीमद्रमारमण गोविंद हरि लक्षंद्र वेंडी आंजनेयाज्ञः विद्रव्येन हनुमत रुद्रदेव आसनदेव मंत्रशं समर्पयामि ईशानसरोज्जानविदात्मनमस्कारां समर्पयामि अक्षंद्र पूजयेंडी भवादेवाय नमः सर्वादेवाय नमः ईशानदेवाय नमः सूर्यदेवाय नमः रुद्रादेवाय नमः उग्रादेवाय नमः भीमादेवाय नमः मोतदेवाय नमः भवदेवदेवाय नमः सरस्वदेवाय नमः शान्तिदेवाय नमः हंसदेवाय नमः रुद्रदेवाय नमः उग्रदेवाय नमः भीमदेवाय नमः मोतदेवाय नमः भवदेवं तर्पयामि तर्पण చేయండి
भवन देवंतर्पयामि श्रवण देवंतर्पयामि ईशान देवंतर्पयामि वसुदेव देवंतर्पयामि रुद्र देवंतर्पयामि ग्रह देवंतर्पयामि भीम देवंतर्पयामि महान धन देवंतर्पयामि भस देव दिनेश देवंतर्पयामि विघ्नेश देवंतर्पयामि ईशान दिनेश देवंतर्पयामि वसुदेव दिनेश देवंतर्पयामि रुद्र दिनेश दिनेश देवंतर्पयामि उग्र दिनेश देवंतर्पयामि भीम दिनेश दिनेश देवंतर्पयामि महतो देश दिनेश देवंतर्पयामि तर्पयित्वा अघर दृशा रुद्रगायत्रीं जपित्वा रुद्रगायत्री जपन्देन तत्पुरुषात्म्य महादेवाय न रुद्रप्रचोदया तत्पुरुषात्म्य महादेवाय धीमहि न रुद्रप्रचोदया तत्पुरुषात्म्य महादेवाय धीमहि न रुद्रप्रचोदया అనేనా అక్షంతలు నీళ్ళు వదిలిపెట్టండి దాస్ రుద్రాద్రి పైన భవదేవ భవనమస్తు వదిలేసేయండి తోనబాగా తీసుకుని విసరండి ఓం మస ఆస్తే మానస ఇరస ఆస్తి అస్తమస ఆస్తే ప్రజాత మనస్సమస ఆస్తి త్రాందే విద్యామస ఆస్తి వర్షణమస ఆస్తే దేవేభ్య అనే సూత్రాదాపన అక్షంతలు నీళ్ళు వదిలిపెట్టండి స్తోత్రానుదేతాభ్య నమో నమః ద్వితీయరుద్రాక్షకాంతరం సుప్రీతా వ్రతా వందే తులం పరిస్థిత ఆర్పణమస్తు పురాజ్ఞాయాం శ్రీమాన్ శ్రీమతాపరశ్రమతి సమరేంద్ర విద్యార్థం స్తోత్రానుదేతాభ్యర్థం ద్వితీయరుద్రాక్షకాంతం తృతీయోత్తరవర్షామः ఓం భూర్భువస్వః మహాపదన్మాలం విసృజ్య పూర్ణమాలం చావాహయామి అక్షంతలు అవి అటు పారేకు అక్కడే చుప్పల్లో పెట్టు ఎవరైనా రావాలి వచ్చి లేదా అన్నా కాదు అది పెట్టేసి అక్షంద్రేయండి అజోజామి చావాహ్యామి సజోజాతం దాసం సమర్పయామి భయనాది పాద్యం సమర్పయామి భయభస్తాం చర్ఘ్యం సమర్పయామి భగవద్భాయ నమః ఆచమనీయం సమర్పయామి తాం దేవాయ నమః స్నానం వర్ణోభద్రాయ వర్ణం స్నానం చేయించండి నీళ్లు పోయండి పోసేటప్పుడు పాల ప్యాకెట్ అందిస్తుంటారు దగ్గర చిరో పాల ప్యాకెట్ చిరో కొబ్బరికాయ అన్నీ ఇదా నించోవడం కాదు కానీ మంత్రాన్ని కలిసి పోతూ ఉండాలి ఇచ్చేయి వాళ్ళు పోసుకుంటారు ఇచ్చేసేయి అలా వెయిట్ చేసి వస్తాయి వర్ణోభద్రాయ వర్ణం నమస్తే రుద్రమదృశ్య నమః నమస్తే శరణే బాహుభ్యామదే నమః యాదృశ్యస్తోతమా శివం బభూతేదను శివాసురభ్యా యాదవతానుద్రమడయాద రుద్రసవాధనోరఘోరా బాబుగాసని అయా నస్తును వాసంతమయాగిరిసన్ దాభిజాగసీః నామశంగిరిసన్ దోస్తే ఏ పురుషస్తవే శివాంగిరి ధృతాంగురుమాయుగం సే పురుషం జగత్ నమసాత్వాగిరి సాత్సావధామసి అధానస్వరమజే దర్శకం సమనాసతు అజ్జోజ్వక్తా ప్రథమో దైవ్యోభిషగు అయి శ్రమాన్ మే శ్రవా అసధాన్య असव्यस्ताम्रणतवृस्समङ्गलः ये चैमाग्मरुद्राविदो दृक्षस्त्रदा सा सर्वेशाकमडीमहे असव्यापसर्पैनिलगिरिभाविरोहितः तेन गोपादृसदृसमदहार्यः मतेन विश्वाभूतां दृष्टामृडयातनः नमोऽस्मै गिरासहस्राक्षां विदिशे अधस्त्वानोहन्देभ्यो नमः प्रपञ्चनस्वभिहरात्मयोज्यां यास्य दशशोभराताबुघोप अवदच्चधनस्वमस्राक्षितेक्षिते यर्शिलानमुखासिमनस्मनाभ विजनकवर्धनवशिल्यपाणवाकुम्बत अने सन्नस्तेषावृतशृङ्गतिः ज्ञाते हजर्मणिष्मस्य बहुतेदनुः अस्मान् विसंशय अपरिभुज नमस्ते स्वायुधाय नातादृष्णवे वाभ्यां ते नमः बाहुभ्यां तव धर्मणे परधर्मणाय दृस्वाणक्तुसुतः अधर्षस्त्वारे सुनिधेयितं नमस्ते अस्तु भुवनस्वे सुराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निद्राण्यरकण्ठाय मृत्युञ्जयाय सर्वेश्वरा सदा शिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहे सनसान्त्वतेन मानवाक्षयभ्यो हरिकेशवसनामतेन मानवस्यस्मरातिशयमतेन मानव बबलसाभ्याधिनेन्नामतेन मानव हरिकेशावतनपृष्ठानामतेन मानव भवस्य हेजयतामतेन मानव रुद्राताम नक्षत्राणामतेन मानव सुताहञ्चवनानामतेन मानव रोहितास्य रक्षाणामतेन मानव मन्त्राणरक्षाणामतेन मानव भवन्त्या वरसदार्थेनामतेन मानव चेर्घोषं देवतेनामतेन मानव रसनहिताय धावतेस्तनामतेन मस्तामणव्याधना व्याधिनेनामतेन मानव भगवान् सिंहणे
जनानामतेन मानवांशिंगेन मानवावंचिते परंचिते स्थायिनामतेन मानवानि चर्व प्रचारण्यानामतेन मानवसर्गाभिभ्यः जहांसतंशदामतेन मानवा समद्भानक्तंजर्भवन्तानामतेन मानवाष्णेष्णाग्रजागरञ्चानां तेन मानवशमध्वान भाविस्तनो मानवादन मानेभ्य प्रधानभ्यस्तवान मानवा आयच्छद्भ्यस्रभ्यस्तवान मानवास्यद्भाविद्यद्भ्यस्तवान मानवासीनेभ्यस्यानभ्यस्तवान मानवा सुबद्भजागृद्भ्यस्तवान मानव तिष्ठद्भधावद्भ्यस्तवान मानव स्वभावदेभ्यस्तवान मानवा स्वेभ्यः स्वपदेभ्यस्तवान नमः आव्याधिनेभ्यः वेज्यन्तेभ्यस्तवान मानवाभिश्रमदेभ्यस्तवान मानवा कृत्सेभ्यः रसवतेभ्यस्तवान मानव अव्रातेभ्यः प्रातवतेभ्यस्तवान मानव गणेभ्यः गणवतेभ्यस्तवान मानव विरूपेभ्यः विस्वरूपेभ्यस्तवान मानव महद्भ्यक्षणकेभ्यस्तवान मानव रथेभ्यः रथेभ्यस्तवान मानव रथेभ्यः रथपतिभ्यस्तवान मानव सेनाभ्यस्तवान मानव क्षुद्रभ्यसंहितृभ्यस्तवान मानव स्तक्षद्भ्यः दयारेभ्यसंगलारेभ्यः किन्मारेभ्यस्तवान मानव पंजिष्टेभ्यः मषादेभ्यस्तवान मानव शूद्धानभ्यस्तवान मानव मृगेभ्यस्तवान मानव स्वभ्यः स्वपतिभ्यस्तवान नमः भवाय च रुद्राय नमः सर्वाय वसुदेवाय नमः नीलगिरिवासिकण्ठाय नमः कवचनाय ज्योतिषाय नमः सहस्राक्षाय च शतधन्वने नमः गिरिजाय विष्ठाय नमः विष्णुवाय देशमदे नमः रस्वाय च वामनाय नमः बृहदे च वृषीयसे नमः विद्यासमुद्रे नमः अग्राय ब्रह्माय नमः आदित्याय नमः शीघ्राय शिव्याय च पूर्णाय च आसनाय नमः सहस्राय द्वीप्याय नमः ज्येष्ठाय कनिष्ठाय च नमः पौर्वजाय च वृजाय नमः मध्यमाय च సన్నగానే పెట్టాను రా వస్తూనే ఉంటుంది ఉండని జషాను పూర్వజాజావృతమధ్యాజాలభాయ నమో దిగనాజ సౌభ్యాయ క్షేమ్యాయ చ మర్రాజ ఖలామ సురగాజ సంధ్యా నమో మన్యాద గిక్షాయ నమ స్రవాయ ప్రస్రవాయ నమ आशिषेणाजाय नमः शूराजावन्धे नमः उन्मे च वरोधनाय नमः दिलमे च कवतिनाय नमः श्रुताय नमः सेनाय नमः दन्दभ्याय च हननाय नमः कृष्णाय च ब्रह्मसाय नमः दूताय च प्रेताय नमः शङ्गणे च षडमिदे नमस्ते कृष्णेषु दावजनाय नमः स्वायुधाय नमः श्रुत्याय नमः काट्याय निपनं सुद्याय रसाय नमः नाद्याय सिन्धाय नमः कोप्याय जवट्याय नमः वर्षाय नमः मेघ्याय विद्युच्चाय नमः ईद्राय नमः वाच्याय ऋष्माय नमः वास्तव्याय वास्तुवाय च ओम हर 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 नमः सोमाय रुद्राय नमः साम्राज अरुणाय नमः सिंहाय वसुदेवाय च नमः उग्राज भीमाय नमः अग्रवधा दुरवधा नमः इंद्राज हनियसे नमः क्षयभ्यो हरिकेशभ्यो नमस्ताराय नमः संभवे नमः अभेज नमः सिंहराज महेश्वराय नमः शिवाय शिवद्राय नमः स्थित्याय नमः पार्याय वार्याय च नमः प्रतरणाय च अतरणाय नमः तार्याय जराजाय शिवाय भिन्नाय च नमः श्वेताभ्रवाश्चाय मिलिन्नाय प्रवच्छाय च नमः किगम शिला दक्षिणाय च वदनाय च परस्ताय नमः गोष्ठाय नमः सर्वाय ईशान काट्याय च नमः रेष्ठाय नमः हृदयाय नमः विश्वाय नमः पागम सब्जाय रसमष्काय हरिचाय नमः अप्याय द्रप्याय च ऊर्माय सुनाय वन्नाय वनसिद्धाय नमः गुणमाणाय च अभिघ्नते नमः आखिदते च प्रखिदते नमः हृदयेभ्यो देवानागमहृदयेभ्यो नमः क्षीणकेभ्यो नमः जनवत्केभ्यो नमः आन्द्रहृदयेभ्यो नमः आमीवत्केभ्यः द्रावेन्धः स्विदृढशामषामसनामभेर्मरुमहेशां किञ्चनामोदयते रुद्रस्वात् नमः शिवा स्वाहा भेषति शिवा रुद्रस्य भेषति या नमः दिवसे मा रुद्रादिवसे गवर्धने शैद्वीराय प्रभ्रामहे मधुं धांसमुदेश्वदेवसंष्णग्रामे अस्मिन्ननातरं वडानरुद्रवदनमैश्वदेक्षैद्वीराय नमः सावधेमते यश्चन्द्रस्मरादेवदस्सान्द्रमणितो मानवान्मानोर्भगमानुषुतमानुषुतं मानवधि इतरमोत मातरं प्रियामानस्तनुवार्द्रीषामानस्तकेतन यमानायुष्मानो गोषु मानो स्वेषु रीर्षः विरान्मानो ध्रुवामिदवधेरविष्णुः नमः सावधेमते आराते गोहिरोषकिने क्षेद्वीराय सुनस्मते सुरक्षादिनो हैसेव प्रो यथा जनसुरमच्छद्विप्रहाः स्तुहि श्रुतंगतहिवानमृगन भवति मद्रुणादित्यद्रस्तवानः अन्यस्मने बन्धु सेना आवरणरुद्रस्य हितरुणक्तु परित्यक्षमुदरगायोः अवस्रामोध्वस्समेढ्यस्नामृड्यामेष्णुतमसुवानसुमना भव रमे वृक्षाय धनुधायत्मसनादुर्नागमे प्रदागहि विकिरदलो नमस्ते अस्तु भगवः यास्ते हस्रगमयते अन्यवस्वने बन्धुताः अस्राणसहस्रदाभा भवस्तवहेदयः स्वामी स नवः प्राचीन अम्बिका गुरुधि अस्राणसहस्रे रुद्रादिभूम्यां येषाकं सहस्रो जनवसि अस्मिन् महत्यन्नवे अन्तरिक्षे भवाधि एकवासिकण्ठा आसराक्षमातराः एकवासिकण्ठादिकं रुद्रापसृताः ये सुन्दरान्यलग्रे भाविलोहिताः ये भूतानामदेवशासकवर्धिनः ये अन्येषु युज्यन्ति पात्रेषु तो जनान् ये वधाम्बदरक्षा रुदाविदः देधानि
धर्मान्तस्थे शाकं सहस्रसे मार्द्रेभ्य वृद्धां ये दृक्षे दिव्यशामन्नं वातो वर्षमशस्तेभ्यस्य प्रातिर्दर्शनास प्रदेते दशोदितेरसोर्ध्वास्तेभ्यो नमस्ते न व्रयन्तु निष्मस्य नोद्वेष्टितं भोजं दधामि त्र्यम्बकं जामहे सुगन्धिं पुष्टिवर्धनं द्वार्गमेवन्धनान् च शिमामृतात् य रुद्राग्नयोऽप्सषदेश रुद्रा विश्वा भवनावे तस्मै रुद्राय नमोऽस्तु एतत्समयं वा सामुच्चवर्मत्याहन्तवे तान् यज्ञस्माय सर्वान् विजामहे मुच्चवै स्वाहा प्राणानाय सद्रमाविशान्तयः जनानेन आप्याय स्व नमो रुद्रा विष्णुर्मे पाहि ओम शांति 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 दासिभो यजमानस्य सर्वापमर्चनस्य तो आयुर्वर्धताम् संचमेमस्य व्रञ्चमेन कामस्य मेगावस्य वदनचमेश्रेयस्मस्य सद्रणचमे दादिमे धतादिमे क्षमस्य हस्मचमेमस्मे समस्मे ज्ञानस्मे वृद्धस्मे रञ्चमे नैष्टमे प्रथमवर्चमे दिवास्मे चमे शोषाचमे सुदीनञ्चमे सन्तुष्टमभीं समार्तमस्वभीं दत्ताम् वर्णस्य मन्यो भेन् दधा नवदेशत्रवप्रा आदिदासु अपनलयन्ताम् स्वत्राहदापनमः भावदेवाय नमः स्नानं समर्पयामि ज्येष्ठान् महावस्त्राद्मक्षतां समर्पयामि अक्षन्द्रवेण्डि श्रेष्ठानोपेदाद्मक्षतां समर्पयामि रुद्राणि महावर्णाद्मक्षतां समर्पयामि कालाय नमः गन्धान् धारयामि फलविग्रणाय नमः अक्षतां समर्पयामि बलविग्रणाय नमः पुष्पं समर्पयामि मलाय नमः धूपमा ग्रापयामि मलप्रणाय नमः दीपं दर्शयामि मलप्रणाय नमः दीपं दर्शयामि धूप दीपान्तरं शुद्धा समर्पयामि सर्वभूतमनाय नमः नैवेद्यं पुट्टी पैन పెట్టండి పుట్టిన పైన పెట్టండి नैजमेटन ओम भूर्भुवः स्वः सुद्रवरे एण्यम्बर्गधेन प्रचोदया आसितमञ्जामृतमस्मदरनामदर्शनार्थं मार्गेण ओम प्रणय स्वाहा अपनाय स्वाहं जनाय स्वाहं जनाय स्वाहा समानाय स्वाहं ब्रह्मणाय स्वाहा मध्ये मध्ये समर्पयामि वरदाजनसूत्रां समर्पयामि स्तवृक्षाणां पारुक्षाणां गे सिद्धाजनं समर्पयामि अनान्मनाय नमः ताम्बूलं समर्पयामि ताम्बूलनादनं सिद्धाजनं समर्पयामि अघोरेभ्य चित्रा नीराजनं ददाति गाड़ी కూర్చోండి ఇంకా ఇంకోటి వెళ్ళేసుకో వేరే వెళ్ళకపోతే ఇంకా 4 వేసుకో ఓం యథాఘాం కృష్ణాయాం దశమ్యాం మందవాసరే పూర్వాభద్రా ప్రబోధాయ ఆంజనేయాయ మంగళం स्तोत्रमादाभ्यो नमः कर्तूर्नामनिरान्दर्शयामि निरायनान्तरं शुद्धाचमनीयं समर्पयामि अन्तर्गृहस्त्वमङ्गलानि भवन्तु नित्यहरस्त्वं नित्यमङ्गलानि भवन्तु नमस्करोमि जय श्रीमद्रमारमण गोविन्द हरि अक्षन्द्रवेण्डि आञ्जनेयाय विद्महे पवित्रमेन्न हनुमत्प्रचोदयात् स्वं देवमन्त्रपुष्पं समर्पयामि ईशान सर्वज्ञानामित आत्मनमस्कारां समर्पयामि अक्षन्द्रपूज्येण्डि भवाय देवाय नमः सर्वाय देवाय नमः ईशानदेवाय नमः बसुरदेव देवाय नमः रुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः महतो देवाय नमः भवस् देवसुपत्न्यै नमः देवसुपत्न्यै नमः ईशान देवसुपत्न्यै नमः बसुरदेव देवसुपत्न्यै नमः रुद्रस्य देवसुपत्न्यै नमः उग्रस्य देवसुपत्न्यै नमः भीमस्य देवसुपत्न्यै नमः महतो देवसुपत्न्यै नमः भावं देवं तर्पयामि तर्पण చేయండి భావం దేవం తర్పయామి శిరం దేవం తర్పయామి ఈశాన్ దేవం తర్పయామి వసుదేవం దేవం తర్పయామి రుద్రం దేవం తర్పయామి ఉగ్రం దేవం తర్పయామి భీమం దేవం తర్పయామి महान धन्यवाद तर्पयामि भवस् देवसुपत्न्यै तर्पयामि तर्पयामि देवसुपत्न्यै तर्पयामि तर्पयामि ईशान देवसुपत्न्यै तर्पयामि तर्पयामि वसुदेव देवसुपत्न्यै तर्पयामि तर्पयामि रुद्रदेवसुपत्न्यै तर्पयामि तर्पयामि इंद्रस्य देवसुपत्न्यै तर्पयामि तर्पयामि भीमस्य देवसुपत्न्यै तर्पयामि तर्पयामि महतो देवसुपत्न्यै तर्पयामि तर्पयामि ये तर्पयित्वा अगर वृषाय रुद्रगायत्रीं जपित्वा रुद्रगायत्री जपं చేయండి అందరూ జపకల్లా అందరూ స్థానం చేసిన వేరండి
అందరూ వెళ్ళిపోయారు సార్ గణేష్ వచ్చేయండి అర్థమైందా అంటే గణేష్ వచ్చేయండి తొందరండి తీసుకెళ్ళండి పంపించు నలుగురు వెళ్తారు తర్వాత వెళ్ళి అంటా అంటా ఏయ్ అనేనా అక్షంతరం నీళ్ళు వదిలిపెట్టండి ముద్రా దీపన భవతి శ్రమ సూత్రం వేదాస్ప్రీత భవృతా భవన్ చేతున్నా ప్రేసరామస్తు ఆశా ఆస్తే బాగా తీసుకోండి ఆశ ఆశ మానసాయ ఆశ ఆశ ప్రయాస్తం ఆశ ఆశ దాత్మన సువాస ఆశ్రమ హిరణ్యవర్ణ హిరణ్య రూపాయ హిరణ్యపదయం విగాపతయం మాపతయే వసుపతయే నమో నమః అధం సత్యం వరం బ్రహ్మపురుషం విష్ణుగళముద్రాయ నమో నమః తాంబూల శిరోపచార పూజాం సర్వం సూత్రాది విధనాదాభ్య నమో నమః అక్షంతరో నీళ్ళు త్రిదేవద్రాక్షేకాంతరం సుప్రీత సువర్ణ వృతా భవంతేతరం పరమేశ్వరార్పణమస్తు पुराज्ञानसेष्टायां सिद्धो श्रीमान् श्रीमतः श्रीमति सप्रेश्वर प्रीत्यर्थं धृतराष्ट्रकान्तरं चतुर्धरुद्रवाराभिषेकं करिष्यामः ओं भूर्भुवस्वः प्रसन्नाभ्यः उत्तरेन्द्रियश्राणमः वनमाल्यं विसृज्य చుక్కలు తీసుకో చుక్కలు తీ వాడు తీస్తున్నాడు सज्जवा जागृजामि चावाहयामि अक्षत्र वेंडी अजो जातरम दासम समर्पयामि भय भयनाथ भाज्यम समर्पयामि नीళ్ళు भय भयसाम चर्घ्यम समर्पयामि भवद्भावाय नमः आचमनीयम समर्पयामि वामदेवाय नमः स्नानं वनोदर्द्राय पालिबुवाड़की वनोदर्द्राय ओन्नम घंटा वस्तरा घंटा वनोदर्द्राय भवन्नं नमस्ते रुद्रमदर्शवे नमः नमस्ते शरणे बाहुभ्यां उदय नमः या दशसूतमा शिवं बभूते नमः विवासरव्या यादवदान्द्रमणयः अदर्द्रसवादन्मरभवस्नि या नस्तनवासन्तमयागिरिसन्तापितागसैः कांशङ्गिरिसन्धस्ते पृष्ठस्तवे शिवाङ्गिरिद्रदाङ्ग्रमायगं सेवृषन्दयतु यनसात्वागिरिसाच्छापदामसि दानसरमजयदर्शकं समनासितु मध्योदक्ता प्रथमो देव्योऽभिषेको अयसर्वान्मे सर्वा आसाधन्यः असव्यस्थामृतप्रस्सुमङ्गलः ये जमारुद्राब्जाक्षरे अगमणीमहे असव्यावसर्वैनगिरिबाबिलायुधः अध्ययनं गोपादृशमदृशमदाद्यः अध्ययनं विश्वापदं दृष्टामृडयातनः नमोऽस्तेग्रहसहस्राक्षामिषे अधःसत्त्वानोहं देभ्यः नमः ब्रह्मचन्द्रस्तभरात्मयोज्याम् आस्ति दशषपराता भुभोवक अवतच्चधन श्राक्षिदेशिदे चर्हिल्लानं दास्मनस्मना भव विद्येनाकवर्धनवसे लोपाणभागं विधा मुचिदास्ते ने सन्नस्तेषं संगतिः याते हितिरमणकृष्णस्ते बहुतेनो अस्मान् संशय अपरिभुज नमस्तेस्त्वायुधाय न तथा विष्णवे उभाभ्यां ते नमो बाहुभ्यां दधनुणे परिचयधनुणस्वाणब्दुस्तः अधेषिस्तवारे सुनुधेयितं नमस्तेऽस्तु भुवनस्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय एकाग्निकालाय कालमिन्द्राण्यलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदा शिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहे सेनान्यशान्तिपते नमो नमः वृक्षेभ्यो हरिकेशवसनामते नमो नमः सुस्मिराय तुष्यमदेवधेनामते नमो नमः स्वप्रसाव्याधिनयन्नानामते नमो नमः हरिकेशावतनविष्टानामते नमो नमः भवस्य हेजयतामते नमो नमः रुद्राय तामनेक्ष क्षेत्रानामते नमो नमः सुविधाहञ्जवनानामते नमः रोहिताय स्तवृक्षाणामते नमो नमः मन्त्रिणमण्डलक्षाणामते नमो नमः भवन्ते परस्वाक्षीनामते नमो नमः उच्चैर्घोषं देवत्यनामते नमो नमः कृष्णवेदायधावतस्मनामते नमः नमस्ताः महाव्याधिना व्याधिने नामते नमो नमः भगवान् सिंहणे स्तनानामते नमो नमः सिंहनामते नमो नमः पंचदे परिवंचदे स्थायुनांबदये नमो नमो निचरमे परिसरायाज्ञानांबदये नमो नमः श्राविभ्यो जिघागं दद्भ्यामष्टदांबदये नमो नमः समुद्भ्यानत्कञ्चरद्भ्यः प्रकृन्तानांबदये नमो नमः उष्णीशिने गिरिचराय कलञ्चानांबदये नमो नमः
विषमद्भ्यो धन्वाभिभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमः स्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः व्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः गुणाभ्यस्त्रकुंहदीभ्यश्च वो नमो नमः कृच्छेभ्यो कृच्छपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमः रथेभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमः स्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृभ्यः धन्वकृभ्यश्च वो नमो नमः मृगयेभ्यः श्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेधुष्टमाय च शमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च बर्हीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमः मध्यमाय च प्रगल्भाय च नमः जघन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिचर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च शरथाय च नमः शूराय च वभिन्दते च नमो वर्मिने च वरूथिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमर्शाय च नमो देवताय च प्रहिताय च नमो निषङ्गिने च शुधिमदे च नमस्तीक्ष्णे शवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः कार्त्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्दाय च नमः कूप्याय च वट्याय च नमः वर्ष्याय च नमः मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमः वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वधाय च दूरे वधाय च नमो हन्द्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च वत्रणाय च नमः आतार्याय च लाद्याय च नमः शिष्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इरिण्याय च प्रपथ्याय च नमः किगुंशलाय च क्षयनाय च नमः कवर्दिनाय च परस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्थल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सौम्याय च नमः पर्ण्याय च पर्णसिद्ध्याय च नमः पकरमानाय च अभिज्ञते च नमः आख्यदते च प्रेख्यदते च नमो वह्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः अनिर्हतेभ्यो नमः अमीवत्केभ्यः द्रापे अन्धतस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभ्यर्मा रमो येषां किञ्चनाममत् याते रुद्रशिवा तनु शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी दयानं रडजीवसे हिमागं रुद्राय तपसे कवर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननात्रं रुद्रतनमये स्कर्धे क्षयद्वीराय नमसा विधेमते यच्छञ्च योश्च मनुराय जे पिता ददश्यामदवरुद्रप्रणीतौ मानव महान्तमतमानो अर्भगं मानव क्षन्तमतमानो क्षितं मानवमध्ये पितरं मोतमातरं प्रियामानस्तनुवर्धरीर्षः मानस्तोकेतन ये मानायुष्मानो घोषमानो अश्वेश्वरीर्षः वीरान् मानोरुद्रभामितोऽवधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्नवतपुरुषज्ञे क्षयद्वीराय नमस्मेते अस्तु रक्षा च नाथिचिदेव ब्रोह्यथा च नः शर्म यच्छद्विवरहाः स्तुहि श्रुतङ्गर्त सदयीवानं रगन्न भीममुपहत्तमुग्रं व्रडाजरित्रेरुद्रस्तवानो अन्यन्ते अस्मन्नेव पन्तु सेनाः परिणरुद्रस्य हेतृवर्णक्तिपरित्वेषस्य धर्मतर्घायोः अवस्थिरामखवद्भ्यस्तनिष्वमेध्वस्तकायुधनयाय नृडया मेधुष्टमशिवतमशिवोनस्वमना भव परमे वृक्षायुधन्निधाय कृत्तिं वसानाचरपिनाकं बिभ्रदागहि विगिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्नेव पन्तुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः प्राचीनामखाकृतिः सहस्राणि सहस्रशो ये रुद्रादिभूम्यां येषाकं सहस्रयो जने वधन्वा धन्मसि
अस्मिन् महत्यर्नवेऽन्तरिक्षे भवाधि नीलग्रीवाशितिकण्ठा शर्वाधाक्षमाचराः नीलग्रीवाशितिकण्ठादिवकं रुद्रापश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कवर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु विबुधो जनानु ये पथाम्बद्धि रक्षयायिलवृदा युयुधः ये अर्धानि प्रचरन्ति सृकावन्तो निषङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्मान् तन्मसि नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये दिव्येषामन्नम्बादो वर्षमिषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशोर्धेचेर्दशोर्धास्तेभ्यो नमस्ते न मृडयन्तु ते यन्तिष्म यश्च न अद्वेष्टितं भोजम्भे दधामि त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्र अग्नौ यो अप्सु यो औषधीषु यो रुद्र विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमयुतं पाशमृत्यामर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरुद्रामा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवोम् संसृष्टन्तनमभयं समाकृतमस्मभ्यं दत्तामरुणश्च मन्युः भियन्दधाना हृदयेषु शत्रवः पराजितासो अपनदयन्तां धन्वनागा धन्वना जिञ्जयेम धन्वना तीव्राः समदो जयेम धनुष्यत्रोर्पकामं कृणोति धन्वना सर्वाः प्रतिशो जयेम रसश्च मे घृतञ्च मे मधुच मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च मौद्भिद्यञ्च मे रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे कूयवाश्च मे अन्नञ्च मे क्षुच्च मे प्रीहयश्च मे यवा